सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् कश्चन शिष्यः आचार्यम् अपृच्छत्, श्रीमन्, अस्माभिः अत्र ग्रन्थाः अधीयन्ते, ज्ञानं सम्पद्यते च। मम प्रश्नः, एतस्मात् ज्ञानात् किं प्रयोजनं? वृत्तिप्राप्तिः, मानसम्मानप्राप्तिः च एव एतस्य प्रयोजनम् इति। तदा आचार्यः अवदत्, तावदेव न, इतोपि अधिकं प्रयोजनम् अपि अस्ति ततः। तत्तु कालान्तरे ज्ञायेत त्वया इति शिष्यः प्रतिवचनं किमपि अवदन् स्वस्थानम् अगच्छत्। कदाचित् आचार्यः तम् आहूय कञ्चित् ग्रन्थं दत्त्वा अवदत्, एतं ग्रन्थं मम प्रकोष्ठे स्थापय इति। शिष्यः ग्रन्थं स्वीकृत्य गतः। क्षणाभ्यन्तरे भीत्या प्रत्यागतः सः अवदत्, आचार्यवर्य, प्रकोष्ठे भवन्मञ्चस्य उपरि कश्चन सर्पः तिष्ठति। तत् श्रुत्वा आचार्यः हसन्, मम प्रकोष्ठे सर्पः कथं प्रविशेत्? भ्रान्तिः तव। अकस्मात् आगतः स्यात् चेदपि सः एतावता गतः स्यात्। अथवा अहम् एकं मन्त्रम् उपदिशामि, तं जपन् गच्छ, सर्पः प्रकोष्ठात् अपगतः भविष्यति इति। वदन् एकं मन्त्रं बोधितवान्। शिष्यः तं मन्त्रं जपन् प्रकोष्ठं गतवान्। सर्पः तदा अपि मञ्चस्य उपरि आसीदेव। शिष्यः भीत्या प्रत्यागत्य सर्पस्य अनपगमनम् आचार्यं निवेदितवान्। एवं तर्हि दीपं नय, दीपप्रकाशदर्शनात् सर्पः निश्चयेन पलायनं कुर्यात् इति असूचयत् आचार्यः। शिष्यः एकं दीपं गृहीत्वा आचार्यस्य प्रकोष्ठम् अगच्छत्। दीपप्रकाशे तेन दृष्टं यत् मञ्चस्य उपरि तिष्ठति रज्जुः, न तु सर्पः इति। प्रकोष्ठात् बहिः आगतः सः आचार्यं प्रवृत्तं सर्वम् अवदत्। तदा आचार्येण उक्तं, वत्स, अन्धकारकारणात् रज्जुः सर्पः इव अभासत। यदा प्रकाशः नीतः तदा त्वया वस्तुस्थितिः ज्ञाता, भ्रान्तिश्च अपगता। जीवने अपि एवमेव भवति। अज्ञानस्य कारणतः अस्मासु अनेकविधाः भ्रान्तयः जायन्ते। ताः तु बाधेरन् बहुधा। तासां निवारणाय अन्तरङ्गदीपः उद्दीपनीयः। सः अन्तरङ्गदीपः उद्दीपितः चेदेव ज्ञानप्रकाशः प्राप्येत। तत् अन्तरङ्गदीपोद्दीपनं न हि सरलं कार्यं। सर्वे तत् अन्तरङ्गदीपोद्दीपनं कर्तुं न अर्हन्ति। भ्रमजालस्य अपसरणाय, आत्मप्रकाशस्य प्राप्त्यै च निरन्तरगभीरा अध्ययनम् एकमेव शरणम्।